ॐ गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमम्। ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिः सीदसादनम्। प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामवित्र्यवतु। गणेशाय नमः। सरस्वत्यै नमः। श्रीगुरुभ्यो नमः। हरिः ॐ। ॐ शान्ति शान्ति शान्तिः। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। ॐ सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवं विश्वनारायणं देवमक्षरं परमं पदं विश्वतः परमां नित्यं विश्वनारायणगुं हरिं। विश्वमेवेदं पुरुषस्तद्विश्वमुपजीवति पतिं विश्वस्यात्मेश्वरगुं शाश्वतगुं शिवमच्युतं। नारायणं महाज्ञेयं विश्वात्मानं परायणं नारायणपरो ज्योतिरात्मा नारायणः परः। नारायणपरं ब्रह्म तत्त्वन्नारायणः परः। नारायणपरो ध्याता ध्यानन्नारायणः परः। यच्च किञ्चित् जगत् सर्वं दृश्यते श्रूयतेऽपि वा अन्तर्बहिश्च तत्सर्वं व्याप्य नारायणस्थितः। अनन्तमव्ययं कविगुं समुद्रेन्तं विश्वशम्भुवम्। पद्मकोशप्रतीकाशगुं हृदयं चाप्यधोमुखम्। अधो निष्ट्याभितस्त्यान्ते नाभ्यामुपरितिष्ठति। ज्वालमालाकुलं भाति विश्वस्यायतनं महत्। सन्ततगुं शिलाभिस्तुलं भक्त्या कोशसन्निभं तस्यान्ते सुशिरगुं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितं। तस्य मध्ये महानग्निर्विश्वार्चिर्विश्वतोमुखः सोऽग्रभुग्विभजन् तिष्ठन्नाहारमजरः कविः। तीर्यगूर्ध्वमधशायिरश्मयस्तस्य सन्तता सन्तापयति स्वं देहमापादतलमस्तकः। तस्य मध्ये वह्निशिखा अणियोर्ध्वा व्यवस्थितः। नीलतो यदमध्यस्थाद्विद्युल्लेखेव भास्वरा। नीवारशोकवत्तन्वी पीताभा भास्वत्यणुपमा। तस्या आशिखाया मध्ये परमा आत्मा व्यवस्थितः। स ब्रह्म स शिवः स हरिस्सेन्द्रसोऽक्षरः परमस्वराट्। ऋतगुं सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलम्। ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमः। ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्। ॐ शान्ति शान्ति शान्तिः। नमो नमः।